नमस्ते प्रिय प्रेक्षकाः। अत्र अहं ज्योतिषस्य दिग्ग्रहयोगविषयः एव चर्चां करोमि। अत्र दिग्ग्रहयोगे सूर्यशुक्रयोः योगः कथं भविष्यति इति चर्चां वयं कुर्मः। अत्र श्लोकस्य भागः एषः भवति। रङ्ग आयुधैः लब्धस्वं यस्य जनस्य जातके दिग्ग्रहयोगः सूर्यशुक्रयोः दिग्ग्रहयोगः अस्ति चेत् सः पुरुषः ईदृशः भवति। रङ्ग आयुधैः लब्धस्वं सः रङ्गेन आयुधेन च लब्धं स्वं भविष्यति इत्यर्थः। तादृशनरः ईदृशरीत्या लब्धं स्वं भविष्यति। अत्र सूक्ष्मतया अस्य श्लोकस्य अर्थः कर्तुं शक्यते। अत्र रङ्गेषु प्रयोज्यमानेषु आयुधाभ्यासेषु काव्यनाटक अभिनयादि तौर्यत्रिकेषु च लभ्यधनयुक्तः भविष्यति ईदृशः नरः इति श्लोकस्य अस्य वाच्यार्थः। शुक्रः अथवा कविः तौर्यत्रिकस्य आचार्यः भवति। अत्र सूर्येण सह संयोगे सः रङ्गे स्वस्य पाडवम् अत्यन्तं समर्थरूपेण प्रकटयन् एव वर्तते इत्यर्थः। धन्यवादः।